ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇದು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ದಿನ. ನಾನು ಯಾಕೆ ಹೀಗೆ ಹೇಳಿದ್ದಂದ್ರೆ, ಇವತ್ತು ಕಾರ್ತಿಕ ಮಾಸದ ಶುಕ್ಲ ಪಕ್ಷದ ಭಾನುವಾರದ ದಿನ ಪಂಚಮಿ ತಿಥಿ ಬಂದಿದೆ. ಕಾರ್ತಿಕ ಪಂಚಮಿಯ ಈ ದಿನ ನಾವು ಶ್ರೀ ಆದಿಶೇಷ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರದ ಹೆಸರು ಆದಿಶೇಷ ಸ್ತವ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ತಲಾ 108 ಬಾರಿ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಕೇಳಿದ್ರೆ ಸಮಸ್ತ ಸನ್ಮಂಗಳ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ, ಕೀರ್ತಿ ಲಭಿಸುತ್ತದೆ. ಈಗ ಬದುಕಿನಲ್ಲಿ ಯಾವುದೇ ಸಮಸ್ಯೆ ಇದ್ದರೂ ಅದು ಪರಿಹಾರವಾಗುತ್ತದೆ. ನಾಗದೋಷ ಹಾಗೂ ಕಾಳಸರ್ಪದೋಷದಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ. ಜೀವನದಲ್ಲಿ ಏಳಿಗೆಯನ್ನು ಕಾಣಬಹುದು ಮತ್ತು ದೈಹಿಕ ಹಾಗೂ ಮಾನಸಿಕ ಆರೋಗ್ಯ ಉತ್ತಮಗೊಳ್ಳುತ್ತದೆ. ಇವತ್ತು ನಾಗದೇವರ ದೇವಸ್ಥಾನಕ್ಕೆ ಹೋಗಿ ಏಳು ಪ್ರದಕ್ಷಿಣೆಯನ್ನು ಹಾಕಿ, ನಂತರ ದೀಪವನ್ನು ಹಚ್ಚಿ. ಪ್ರದಕ್ಷಿಣೆ ಹಾಕುವಾಗ "ಓಂ ಶ್ರೀ ಆದಿಶೇಷ ನಾಗದೇವಾಯ ನಮಃ" ಅನ್ನುವ ಮಂತ್ರವನ್ನು ಹೇಳಿ. ಜೊತೆಗೆ ಸುಗಂಧಭರಿತ ಪುಷ್ಪವನ್ನು ದೇವರಿಗೆ ಅರ್ಪಿಸಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ದಾಮೋದರದಲ್ಲಿ ದಾಮ ಎಂದರೇನು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಎ ಹಗ್ಗ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಉಮಾಶಂಕರಿ. ಉಮಾಶಂಕರಿಯವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಇವರಲ್ಲಿ ಯಾರು ಆದಿಶೇಷ ನಾಗದೇವರ ಕಿರಿಯ ಸಹೋದರ? ಎ ವಾಸುಕಿ ನಾಗದೇವರು, ಬಿ ಇಂದ್ರದೇವರು, ಸಿ ಅಹೋಬಿಲ, ಡಿ ಅಗ್ನಿದೇವರು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಆದಿಶೇಷಸ್ತವ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಶ್ರೀ ಆದಿಶೇಷಾಯ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಕಲಶವನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಕಲಶವನ್ನು ಖರೀದಿಸಬಹುದು. कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्द ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. ಪಾದುಕೀಭೂತ ರಾಮಸ್ಯ ತದಾಜ್ಞಾಂ ಪರಿಪಾಲಯನ್ ಪಾರತಂತ್ರೇತಿಶೇಷೇ ತ್ವಂ ಶೇಷತಾಂ ಜಾನಕೀಮಪಿ ವಾರುಣೀ ಕೀರ್ತಿ ಸಹಿತಾಯಾನಂತಾಯಾಸ್ತು ಮಂಗಳಂ. ಪಾದುಕೀಭೂತ ರಾಮಸ್ಯ ತದಾಜ್ಞಾಂ ಪರಿಪಾಲಯನ್ ಪಾರತಂತ್ರೇತಿಶೇಷೇ ತ್ವಂ ಶೇಷತಾಂ ಜಾನಕೀಮಪಿ ವಾರುಣೀ ಕೀರ್ತಿ ಸಹಿತಾಯಾನಂತಾಯಾಸ್ತು ಮಂಗಳಂ. ಪಾದುಕೀಭೂತ ರಾಮಸ್ಯ ತದಾಜ್ಞಾಂ ಪರಿಪಾಲಯನ್ ಪಾರತಂತ್ರೇತಿಶೇಷೇ ತ್ವಂ ಶೇಷತಾಂ ಜಾನಕೀಮಪಿ ವಾರುಣೀ ಕೀರ್ತಿ ಸಹಿತಾಯಾನಂತಾಯಾಸ್ತು ಮಂಗಳಂ. ಪಾದುಕೀಭೂತ ರಾಮಸ್ಯ ತದಾಜ್ಞಾಂ ಪರಿಪಾಲಯನ್ ಪಾರತಂತ್ರೇತಿಶೇಷೇ ತ್ವಂ ಶೇಷತಾಂ ಜಾನಕೀಮಪಿ ವಾರುಣೀ ಕೀರ್ತಿ ಸಹಿತಾಯಾನಂತಾಯಾಸ್ತು ಮಂಗಳಂ. ಪಾದುಕೀಭೂತ ರಾಮಸ್ಯ ತದಾಜ್ಞಾಂ ಪರಿಪಾಲಯನ್ ಪಾರತಂತ್ರೇತಿಶೇಷೇ ತ್ವಂ ಶೇಷತಾಂ ಜಾನಕೀಮಪಿ ವಾರುಣೀ ಕೀರ್ತಿ ಸಹಿತಾಯಾನಂತಾಯಾಸ್ತು ಮಂಗಳಂ. ಪಾದುಕೀಭೂತ ರಾಮಸ್ಯ ತದಾಜ್ಞಾಂ ಪರಿಪಾಲಯನ್. पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन्। पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि वारुणीकीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि वारुणीकीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि वारुणीकीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि वारुणीकीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि वारुणीकीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि वारुणीकीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि वारुणीकीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि वारुणीकीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि वारुणीकीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि वारुणीकीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि वारुणीकीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि वारुणीकीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि वारुणीकीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन्। पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽति शेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्। पादुकीभूतरामस्य तदाज्ञां परिपालयन् पारतन्त्रेऽतिशेषे त्वं शेषतां जानकीमपि। वारुणी कीर्तिसहितायानन्तायास्तु मङ्गलम्।